ओं नमो भगवते वासुदेवाय। श्रीशुक उवाच एवं पुरा धारणयात्मजो निर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेदममोघदृष्टिर्यथाप्ययात् प्राग्व्यवसाय बुद्धिः। शाब्दस्य हि ब्रह्मण एष पन्थायन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दतेऽर्थान् मायामये वासनयाशयानः। अतः कविर्नाम सुयावदर्थः स्यादप्रमत्तो व्यवसाय बुद्धिः। सिद्धेऽन्यथार्थेन यतेत तत्र परिश्रमं तत्र समीक्षमाणः। सत्यांक्षितौ किङ्कशिपो प्रयासैर्बाहौ स्वसिद्धे ह्युपबर्हणैः किम् सत्यञ्जलौ किं पुरुधान्नपात्र्यादिग्वल्कलादौ सति किन्दुकूलैः। चीराणि किं पथि न सन्ति दिशन्ति भिक्षान्नैवाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन्। रुद्धा गुहाः किमजितोऽवति नोपसन्नान् कस्माद्भजन्ति कवजो धनदुर्मदान्धान्। एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवाननन्तः तं निर्वृतो नियतार्थो भजेत संसारहेतुः परमश्च यत्र। कस्तान्त्वनादृत्यपरानुचिन्तामृते पशून सतीन्नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणम्। केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरथाङ्गशङ्खगदाधरं धारणया स्मरन्ति। प्रसन्नवक्त्रन्नलिनायते क्षणं कदम्बकिञ्जल्कपिशङ्गवाससं लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम्। उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवम् श्रीलक्ष्मणं कौस्तुभरत्नकन्धरमम्लानलक्ष्म्याः वनमालयाचितम्। विभूषितं मेखलयाङ्गुलीजकैर्महाधनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्चितनीलकुन्तलैर्विरोचमानाननहासपेशलम्। अदीनलीलाहसिते क्षणोल्लसद्भ्रूभङ्गसंसूचितभूर्यनुग्रहम्। ईक्षेत चिन्तामयमेनमीश्वरं यावन्मयो धारणयावतिष्ठते। एकैकशोऽङ्गानि धियानुभावयेत्पादादियावद्धसितं गदाभृतः जितं जितं स्थानमपोह्य धारयेत् परं परं शुध्यति धीर्यथा यथा। यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत। स्थिरं सुखं चासनमाश्रितो यतिर्यदा जिहासुरिममङ्गलोकम् काले च देशे च मनो न सज्जयेत् प्राणान् नियच्छेन्मनसा जितासुः। मनस्वबुद्ध्यामलया नियम्य क्षेत्रज्ञ एतान्निनजेत्तमात्मनि। आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात्। न यत्र कालो निमिषां परः प्रभुः कुतो नु देवा जगताञ्य ईशिरे। न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम्। परं पदं वैष्णवमामनन्ति तद्यन्नेति नेतीत्यतदुत्सिसृक्षवः। विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यार्हपदं पदे पदे। इत्थं मुनिस्तु परमेद्व्यवस्थितो विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिनापीड्यगुदन्ततो निलं स्थानेषु षट्सोन्नमयेज्जितक्लमः। नाभ्यां स्थितं हृद्यधिरोऽप्यतस्मादुदानगत्योरसितं नयेन्मुनिः। ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। तस्माद्भ्रुवोरन्तरमुन्नयेत निरुद्धसप्तायतनोऽनपेक्षः। स्थित्वा मुहूर्तार्धमकुण्ठदृष्टिर्निर्भिद्य मूर्धन् विसृजेत् परङ्गतः।
यदि प्रयास्यन् नृपपारमेष्ठ्यं वैखायसानामुतजद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्तर्बहिस्त्रिलोक्याः पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्यातपो योगसमाधिभाजाम् वैश्वानरं याति विहाय सा गतः सुषुम्नया ब्रह्मपथेन शोचिषा विधूतकल्कोऽथ हरेरुदस्तात् प्रयाति चक्रं नृपशैशुमारम् तद्विश्वनाभिं त्वतिवर्त्य विष्णोरणीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधा रमन्ते अथो अनन्तस्य मुखानलेन दन्तह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वरजुष्टधिष्ठ्यं यद्वै परार्ध्यं तदुपारमेष्ठ्यं न यत्र शोको न जरा न मृत्युर्नार्तिर्न चोद्वेगहृते कुतश्चित् यच्चित्ततोदः कृपयानिदं विदां दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मनापो नलमूर्तिरत्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायुवात्मनाखं बृहदात्मलिङ्गम् घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्याश्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी सभूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्यगत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधम् तेनात्मनात्मानमुपैति शान्तमानन्दमानन्दमयोऽवसाने एतां गतिं भागवतें गतो यः स वै पुनर्नेह विषज्यतेऽङ्ग एते श्रुतीते नृपवेदगीते त्वयाभिपृष्टे ह सनातने च ये वै पुरा ब्रह्मण आह पृष्ट आराधितो भगवान् वासुदेवः न ह्यतोऽन्यः शिवः पन्था विशतः संसृताविह वासुदेवे भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्मकार्ष्ण्येन त्रिरन्वीक्ष्य मनीषया तदध्यवस्यत्कूटस्थो रतिरात्मन्यतो भवेत् भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवत आत्मनः सतां कथामृतं श्रवणपुटेषु संभृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनं नाम द्वितीयोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।